गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धेन्नामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। उमा सभापति जी। Yes, sir. Arivo. शन्नो मित्रः शं वरुणः Shanno mitrasham varunaha. Shanno mitrasham varunaha. शन्नो भवत्वर्यमा Shanno bhavatvaryamam. Shanno bhavatvaryamam. शन्न इन्द्रो बृहस्पतिः Shanna indro brihaspatihi. Chanda indro brihaspatihi. शन्नो विष्णुरुक्रमः Channo Vishnu Rurukramaha. Channo Vishnu Rurukramaha. नमो ब्रह्मणे Namo Brahmane. Namo Brahmane. नमस्ते वायो Namaste Vayo. Namaste Vayo. त्वमेव प्रत्यक्षं ब्रह्मासि Tvameva pratyaksham brahmasi. Tvameva pratyaksham brahmasi. त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि रुदं वदिष्यामि रुदं वदिष्यामि तन्मा सत्यं वदिष्यामि सत्यं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु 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 तद्वक्तारमवतु तद्वक्कारमवतु तद्वक्कारमवतु अवतु माम् अवतु माम् अवतु माम् अवतु वक्तारम् अवतु वक्तारम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः सीतालक्ष्मी जी। शिक्षां व्याख्यास्यामः शिक्षां व्याख्यास्यामः शिक्षां व्याख्यास्यामः वर्णस्वरः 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 मात्राबलम् मात्राबलं मात्राबलं सामसन्तानः सामसन्धानः सामसन्धानः इत्युक्तश्रीक्षाध्यायः इत्युक्तशीर्षाध्यायः इत्युक्तशीर्षाध्यायः सह नौ यशः सह नौ यशः सह नौ यशः सह नौ ब्रह्मवर्चसम् सह नौ ब्रह्मवर्चसं सह नौ ब्रह्मवर्चसम् अतातः सगुंहिताया उपनिषदं व्याख्यास्यामः अदात सहिताय उपनिषतं व्याख्यास्यामः अतात सहिताय
अथातसंहिताय उपनिषतं व्यास्यामः पञ्चस्वधिकरणेषु पञ्चस्वधिकरणेषु अधिलोकमतिज्योतिषमतिविद्यमतिप्रजमध्यात्मम् अधिलोकमधिज्योतिषमधिविद्य अधिमत्यात्मम् अधिलोकमधिज्योतिषमधिविद्यमधिप्रजपत्यात्मम् तामहासगुंहिता इत्याचक्षते सा महासहित इत्याचक्षते ता महाहुंसिदा इत्याचक्षते अथाधिलोकम् अदादिलोकम् पृथिवीपूर्वरूपम् पृथिवीपूर्वरूपम् द्यौरुत्तररूपम् द्यौरुत्तररूपम् आकाशः सन्धिः आकाशः सन्धिः श्रीनिधि जी वायुः सन्धानम् वायुः सन्तानम् इत्यधिलोकम् इत्यतिलोकम् अथातिज्योतिषम् हतादिज्योतिषम् अग्निः पूर्वरूपम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आदित्य उत्तररूपम् आपः सन्धिः आपः सन्तिः वैद्युतः सन्धानम् वैद्युतसन्तानम् इत्यतिज्योतिषम् इत्यतिज्योतिषम् अथाधिविद्यम् अथादिविद्यम् आचार्यः पूर्वरूपम् आचार्यपूर्वरूपम् अन्तेवास्युत्तररूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः विद्यासन्तिः प्रवचनगुं सन्धानम् प्रवचनगुं सन्तानम् इत्यधिविद्यम् इत्यतिविद्यम् अथाधिप्रजम् हतादिप्रजम् माता पूर्वरूपम् मातापूर्वरूपम् पितोत्तररूपम् पितोत्तररूपम् प्रजासन्धिः प्रजासन्तिः प्रजननगुं सन्धानम् प्रजननगुं सन्तानम् इत्यधिविद्यम्
इत्यतिप्रजम् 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 स्वामिनाथन जी अथाध्यात्मम् अताध्यात्मम् अताध्यात्मम् अदराहणुः पूर्वरूपम् अदराहणुपूर्वरूपम् अदराहणुपूर्वरूपम् उत्तराहणुरुत्तररूपम् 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 वाक्सन्धिः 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 जिह्वासन्धानम् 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 इत्यध्यात्मम् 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 इतीमा महासगुंहिताः इति मामम सहुंहिताः इति माममाः सगुंहिताः इतीमा महासगुंहिताः इति माममा सहुं इति मा महासगुंहिताः इति मामः सगुंहिताः इति माममः सगुंहिताः பார்த்து படிச்செல்லாம் வராது इतीमा महासगुंहिताः इति मामः सगुंहिताः इति मामः सगुंहिताः य एवमेता महासगुंहिता व्याख्याता वेद पुनः एक य एवमेता य एवमेता य एवमेता महासगुंहिता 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 व्याख्याता वेद व्याख्याता वेद व्याख्याता वेद य एवमेता महासगुंहिता व्याख्याता वेद य एवमेता महासगुंहिता व्याख्याता वेद य एवमेता महासगुंहिता व्याख्याता वेद संदीयते प्रजया पशुभिः संदीयते प्रजया पशुभिः संदीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाध्येन सुवर्गेण लोकेन ब्रह्मवर्चसेनान्नाध्येन सुवर्गेण लोकेन ब्रह्मवर्चसेनान्नाध्येन सुवर्गेण लोकेन शेखर जी यश्चन्दसां वृषभो विश्वरूपः शेखर जी अस्तु यश्चन्दसा वृषभो विश्वरूपः यश्चन्द्रसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव छन्दोभ्योऽध्यमृतात् सम्बभूव छन्दोभ्योऽध्यमृतात् सम्बभूव तमेन्द्रो मेधया आस्पृणोतु समेन्द्रो मेधया आस्पृणोतु समेन्द्रो मेधया आस्पृणोतु अमृतस्य देवधारणो भूयासम् अमृतस्य देवतारणो भूयासम्
अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् शरीरं मे विचर्षणम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा जिह्वा मे मधुमत्तमा जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् कर्णाभ्यां भूरिविश्रुवम् कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेदया पिहितः ब्रह्मणः कोशोऽसि मेदया विहितः ब्रह्मणः कोशोऽसि मेदया विहितः श्रुतं मे गोपाय श्रुतं मे गोपाय श्रुतं मे गोपाय आवहन्ति वितन्वाना आहन्ति वितन्वाना आवहन्ति वितन्वाना शकुन्तला जी धन्यवाद कुर्वाणा क्षीरमात्मनः शकुन्तला जी हाँ, हरिओम जी। कुर्वाणा क्षीरमात्मनः कुर्वाणा चिरमात्मनः कुर्वाणा चिरमात्मनः वासागुंसि मम गावश्च वासाहुंसि मम गावश्च वासाहुंसि मम गावश्च अन्नपाने च सर्वदा अन्नपाने च सर्वदा अन्नपाने च सर्वदा ततो मे श्रियमावह ततो मे श्रियमावह ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा लोमशां पशुभिः सह स्वाहा लोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा आमायन्तु ब्रह्मचारिण स्वाहा आमायन्तु ब्रह्मचारिण स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिण स्वाहा विमायन्तु ब्रह्मचारिण स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिण स्वाहा प्रमायन्तु ब्रह्मचारिण स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिण स्वाहा दमायन्तु ब्रह्मचारिण स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिण स्वाहा शमायन्तु ब्रह्मचारिण स्वाहा श्री विद्या गणेश जी यशो जने सा निस्वाहा यशो जने सा निस्वाहा यशो जने सा निस्वाहा श्रेयान्वस्य सोसा निस्वाहा श्रेयान्वस्य सोसा निस्वाहा श्रेयान्वस्य सोसा निस्वाहा तं त्वा भग प्रविशा निस्वाहा तं त्वा भग प्रविशा निस्वाहा
तं त्वा भग प्रविशानि स्वाहा तमाभग प्रविश स्वाहा तमा भग प्रविश स्वाहा तमा भग प्रविश स्वाहा तस्मिन् सहस्रशाके तस्मिन् सहस्रशाके तस्मिन् सहस्रशाके निबगाहं त्वयि मृजे स्वाहा निबगाहं त्वयि मृजे स्वाहा निबगाहं त्वयि मृजे स्वाहा यतापः प्रवतायन्ते यताय प्रवतायन्ति यताय प्रवतायन्ति यतापः प्रवतायन्ते यतापः प्रवतायन्ति यतापः प्रवतायन्ति यथामासा अहर्जरम् यथा मासा अहर्जरम् यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः एवं मां ब्रह्मचारिणः एवं मां ब्रह्मचारिणः दातरायन्तु सर्वतः स्वाहा दातरायन्तु सर्वतः स्वाहा दातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाबाहि प्रमापद्यस्व प्रतिवेशोऽसि प्रमाबाहि प्रमापद्यस्व प्रतिवेशोऽसि प्रमाबाहि प्रमापद्यस्व जयमाला जी भूर्भुवः सुवरिति वा एतास्तिस्रो व्याहृतयः भूर्भुवः सुवरिदिवा एतास्तिस्रो व्याहृतय भूर्भुवः सुवरिदिवा एतास्तिस्रो व्याहृतय तासामुहस्मैतां चतुर्थीम् तासामुहस्मैतां चतुर्थीं तासामुहस्मैतां चतुर्थीं माहाचमस्यः प्रवेदयते महासमस्त्यः प्रवेदयते महासमस्त्यः प्रवेदयते मह इति मह इति तद्ब्रह्म तद्ब्रह्म स आत्मा स आत्मा अंगा अन्यन्या देवता आह अंगान्यन्या देवताः अंगान्यन्या देवताः भूरिति वा अयं लोकः पूरिति वा अयं लोकः पूरिति वा अयं लोकः भुव इत्यन्तरिक्षम् भुव इत्यन्तरिक्षम् भुव इत्यन्तरिक्षम् सुवरित्यसौ लोकः सुवरित्यसौ लोकः सुवरित्यसौ लोकः विजी जी मह इत्यादित्यः नमस्कारं जी मह इत्यादित्यः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते आदित्येन वाव सर्वे लोका महीयन्ते आदित्येन वाव सर्वे लोका महीयन्ते
भूरिति वा अग्निः भूरिति वा अग्निः भूरिति वा अग्निः भुव इति वायुः भुव इति वायुः भुव इति वायुः सुवरित्यादित्यः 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 मह इति चन्द्रमाः मह इति चन्द्रमा आह मह इति चन्द्रमा आह चन्द्रमसा वाव सर्वाणि ज्योतिर्गुंषि महीयन्ते चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते भूरिति वा ऋचः भूरिति वा ऋचः भूरिति वा ऋचः भुव इति सामानि भुव इति सामानि भुव इति सामानि सुवरिति यजुगुंषि सुवरिति यजुगुंसि सुवरिति यजुगुंषि विजयलक्ष्मी रामचंद्र जी मह इति ब्रह्म महयति ब्रह्म महयति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते ब्रह्मणा ब्रह्मणा वा सर्वे वेदा महीयन्ते ब्रह्मणा वा सर्वे वेदा महीयन्ते भूरिति वै प्राणः भूरिति वै प्राणः भूरिति वै प्राणः भुव इत्यः पानः भुव इत्यपानः भुव इत्यपानः भुव इत्यः पानः भुव इत्यपानः भुव इत्यपानः सुवरितिव्यानः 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 मह इत्यन्नम् महयत्यन्नम् महयत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते अन्नेन वाव सर्वे प्राणा महीयन्ते अन्नेन वाव सर्वे प्राणा महीयन्ते प्राणा महीयन्ते प्राणा महीयन्ते प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्धा तावा एताश्चतस्रश्चतुर्धा तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः चतस्रश्चतस्रो व्याहृतयः चतस्रश्चतस्रो व्याहृतयः तायो वेद तायो वेद तायो वेद स वेद ब्रह्म सवेद ब्रह्म सवेद ब्रह्म सर्वे एस्मै देवा बलिमा वहन्ति सर्वेस्मै देवा बलिमा वहन्ति सर्वेस्मै देवा बलिमा वहन्ति यामिनी जी स य एषो ॐ तः हृदय आकाशः जी सारी जी
स य एषोऽन्तः हृदय आकाशः स य एषोऽन्तः हृदय आकाशः स य एषोऽन्तः हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः तस्मिन्नयं पुरुषो मनोमयः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अमृतो हिरण्मयः अमृतो हिरण्मयः अन्तरेण तालुके अन्तरेण तालुके अन्तरेण तालुके य एष स्तन इवावलम्भते य एषस्तन इवावलम्बते य एषस्तन इवावलम्बते तेन्द्रयोनिः सेन्द्रयोनिः सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते यत्रासो केशान्तो विवर्तते यत्रासो केशान्तो विवर्तते व्यपौह्य शीर्षकपाले व्यपोह्य शीर्षकपाले व्यपोह्य शीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भूरित्यग्नौ प्रतितिष्ठति भूरित्यग्नौ प्रतितिष्ठति भुव इति वायो भुव इति वायौ भुव इति वायौ सुप्रजा सुवरित्यादित्ये भुवरित्यादित्ये सुवरित्यादित्ये मह इति ब्रह्मणि मह इति ब्रह्मणि मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति स्वराज्यम् आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् आप्नोति मनसस्पतिम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः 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 श्रोत्रपतिर्विज्ञानपतिः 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 एतत्तथो भवति एतत्तथो भवति एतत्तथो भवति आकाशशरीरं ब्रह्म आकाशशरीरं ब्रह्म आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मन आनन्दम् सत्यात्मप्राणारम्भं मन आनन्दम् सत्यात्मप्राणारम्भं मन आनन्दम् सत्यात्मप्राणारामं मन आनन्दम् सत्यात्मप्राणारामं मन आनन्दम् सत्यात्मप्राणारामं मन आनन्दम् शान्तिः समृतममृतम् शान्तिः समृतममृतम् शान्तिः समृतममृतम् इति प्राचीनयोग्योपास्व इति प्राचीनयोपास्व
इति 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 प्राची इति प्राचीनयोग्योपास्व इति प्राचीनयोग्योपास्व इति प्राचीनयोग्योपास्व भुवनेश्वरी विश्वनाथन जी पृथिव्यन्तरिक्षम् हरि ओम् पृथिव्यन्तरिक्षं पृथिव्यन्तरिक्षम् द्यौर्दिशो वान्तरदिशाः द्यौर्दिशो वान्तरदिशाः द्यौर्दिशो वान्तरदिशाः पृथिव्यन्तरिक्षं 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 द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यः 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 चन्द्रमा नक्षत्राणि चन्द्रमा नक्षत्राणि चन्द्रमा नक्षत्राणि अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो आप ओषधयो वनस्पतय वनस्पतय आकाश आत्मा आप ओषधयो वनस्पतय आकाश आत्मा आप ओषधयो वनस्पतय आकाश आत्मा आप ओषधयो वनस्पतय आकाश आत्मा आकाश आत्मा आकाश आत्मा आप ओषधयो वनस्पतय आकाश आत्मा आप ओषधयो वनस्पतय आकाश आत्मा आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् इत्यधिभूतम् अथाध्यात्मम् अधात्यामम् अथाध्यात्मम् अधाध्यात्मम् प्राणो व्यानोपान उदानः समानः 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 प्राणो
प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनो वाक्त्वक् चक्षुश्रोत्रं मनो वाक्त्वक् चक्षुश्रोत्रं मनो वाक्त्वक् चर्ममागसग्गस्नावास्तिमज्झा चर्ममागसग्गस्नावास्ति स्नावास्तिमज्झा स्नावास्तिमज्जा चर्ममागस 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 सग्गस सग्गस्ना सग्गस्नावास्तिमज्जा सग्गस्नावास्तिमज्झा सग्गस्नावास्तिमज्जा सग्गस्नावास्तिमज्जा चर्ममागसग्गस्नावास्तिमज्झा चर्ममागस्नग्गस्नावास्तिमज्जा मज्जा चर्ममागसग्गस्नावासक्तिमज्जा येधति विधाय एतति विधाय ऋषिरवोचत् ऋषिरवोचत् येधति विधाय ऋषिरवोचत् एतति विधाय ऋषिरवोचत् एतति विधाय ऋषिरवोचत् पाङ्क्तं वा इदगुं सर्वं पाङ्क्तं वा इदगुं सर्वं पाङ्क्तं वा इदगुं सर्वं पाङ्क्ते नैव पाङ्क्तग्स्पृणोतीति पाङ्क्ते नैव पाङ्क्तगस्पृणोतीति पाङ्क्ते नैव पाङ्क्तगस्पृणोतीति पाङ्क्ते नैव पाङ्क्तग्स्पृणोतीति पाङ्क्ते नैव पाङ्क्तगस्पृणोतीति पाङ्क्ते नैव पाङ्क्तगस्पृणोतीति गोविंदराजन जी ओमिति ब्रह्मा नमस्कार ओमिति ब्रह्म ओमिति ब्रह्म ओमिति तगुं सर्वं ओमिति तगुं सर्वं ओमिति तगुं सर्वं ओमित्येत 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 धनुकृति धनुहृति धनुहृति हस्मवा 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 अप्योश्रा अभ्योस्रा अभ्योस्रा वयेत्या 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 श्रावयन्ति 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 वयेत्या श्रावयन्ति वयेत्या श्रावयन्ति वयेत्या श्रावयन्ति
अभ्योश्रावयेत्याश्रावयन्ति अभ्योस्रावयेत्याश्रावयन्ति अभ्योस्रावयेत्याश्रावयन्ति अभ्योश्रावयेत्याश्रावयन्ति अभ्योस्रावयेत्याश्रावयन्ति अभ्योस्रावयेत्याश्रावयन्ति ओमित्येतदनुकृति ओमित्येतदनुस्यगि ओमित्येतदनुहृति ओमित्येतदनुकृतिः ओमित्येतदनुहृतिः स्मवा ओमित्येतदनुहृति सस्मवा अभ्योश्रावयेत्याश्रावयन्ति अभ्योस्रावयेत्याश्रावयन्ति अभ्योस्रावयेत्याश्रावयन्ति ओमित्येतदनुकृतिः स्मवा अभ्योश्रावयेत्याश्रावयन्ति ओमित्येतदनुहृतिः स्मवा अभ्योस्रावयेत्वाश्रावयन्ति ओमित्येतदनुहृतिः स्मवा अभ्योस्रावयेत्याश्रावयन्ति ओमित्येतदनुकृतिः स्मवा अभ्योश्रावयेत्याश्रावयन्ति ओमित्येतदनुहृतिः स्मवा अभ्योस्रावयेत्याश्रावयन्ति ओमित्येतदनुहृतिः स्मवा अभ्योस्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओमिति सामानि गायन्ति ओमिति सामानि गायन्ति ओगुं शोमिति ओगुं सोमिति ओगुं सोमिति शस्त्राणि शगुंषन्ति शस्त्राणि सगुंषन्ति शस्त्राणि सगुंसन्ति शस्त्राणि शगुंसन्ति शस्त्राणि सगुंसन्ति शस्त्राणि सगुंसन्ति ओगुं शोमिति शस्त्राणि शगुंसन्ति ओगुं सोमिति शस्त्राणि सगुंसन्ति ओगुं सोमिति शस्त्राणि सगुंसन्ति करेक्ट वो ओमित्यध्वर्युः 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 प्रतिगरम् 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 प्रतिगृणाति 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 ओमित्यध्वर्युर्प्रतिगरम् प्रतिगृणाति ओमित्यध्वर्युः प्रतिगरम् प्रतिगृणाति ओमित्यध्वर्युः प्रतिगरम् प्रतिगृणाति ओमित्यध्वर्यो प्रतिगरम् प्रतिगृणाति ओमित्यध्वर्यु प्रतिगरम् प्रतिगृणाति ओमित्यध्वर्यु प्रतिगरम् प्रतिगृणाति ओमिति ब्रह्मा प्रसौति ओमिति ब्रह्मा प्रसौति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्र ओमित्यग्निहोत्र
ओमित्यग्निहोत्र मनुजानाति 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 ओमित्यग्निहोत्रमनुजानाति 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 ओमिति ब्राह्मणः ओमिति ब्राह्मणः ओमिति ब्राह्मणः प्रवक्षन्नाः प्रवशन्नाः प्रवशन्नाः प्रवक्षन्नाः प्रवक्षन्नाग प्रवक्षन्नाः ब्रह्मोपाप्नवानीति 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 ओमिति ब्राह्मण प्रवक्षन्नाः ओमिति ब्राह्मण प्रवक्षन्नाग ओमिति ब्राह्मण प्रवक्षन्नाः ब्रह्मोपाप्नवानीति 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 ओमिति ब्राह्मण प्रवक्षन्नाः ब्रह्मोपाप्नवानीति ओमिति ब्राह्मण प्रवक्षन्नाः ब्रह्मोपाप्नवानीति ओमिति ब्राह्मण प्रवक्षन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति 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 हरिशंकर जी नमस्कार ऋतं च स्वाध्याय ऋतं च स्वाध्याय ऋतं च स्वाध्याय प्रवचने च प्रवचने च प्रवचने च ऋतं च स्वाध्याय प्रवचने च ऋतं च स्वाध्याय प्रवचने च ऋतं च स्वाध्याय प्रवचने च प्रवचने च प्रवचने च प्रवचने च सत्यं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्न्यश्च स्वाध्याय प्रवचने च
अग्न्यश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च मानुषश्च स्वाध्याय प्रवचने च मानुषश्च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजनस्वाध्याय sorry प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति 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 सत्यवचा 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 सत्यवचारातीतरः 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 तप इति तप इति तप इति तपो नित्यः तपो नित्यः तपो नित्यः पौरुषिष्टिः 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 स्वाध्याय वाद्याय वाद्याय प्रवचने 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 ये वेति ये वेति ये वेति नाको मौद्गल्यः नाको मौद्गल्यः नाको मौद्गल्यः तद्वितप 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 तद्वितपः तद्वितप तद्वितप तद्वितपः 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 तद्वर्म या सेत சொல்லும் போது சொல்லிக்கலாம் तद्वितपः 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 कंटिन्यूअस क्लास पद्मावती जी जी तद्धि तपः व तद्वितपः व जी तद् तद् ध ध ध ध तद् ध ध वर्ग तद्वि तद्वि तद्विद तद्वि तद्वितपस्तद्वितपः புக்ல தத்தி தப்பஹான்னு கொடுத்திருக்கு ஜி தத்தீனா போடு தத்தீ போடு தத்தீதா கொடுத்திருக்கு तद्धितपत् தத்தி தபஸ்தா ஓகே எனக்கு தெரிஞ்சு வி உண்டு எனிவே நான் சாண்டிங் கேட்டுட்டு சொல்றேன் ஓகே ஓகே ஜி कुंतला जी सेम डाउटा
ஓகே ஆமாஞ்சி. ஓகே. இல்ல சான்ஸ்கிரிட்ல சரியா எழுதியிருக்கு ஜி. தத்வி. தத்வி இருக்குல்ல, எனக்கு வி இருக்க மாதிரி தான் இருக்கு புக்ல. இல்ல வி இல்ல தத் வி சான்ஸ்கிரிட்ல தான் இருக்கு. சான்ஸ்கிரிட்ல தத்வி தபான்னு போட்டிருக்கு. வேத வி தமிழ்ல இருக்கு. ததி. சான்ஸ்கிரிட்ல த- சான்ஸ்கிரிட்ல வா செக் இல்ல பண்ணிட்டு சொல்றேன். தத்வி செக் தான் பண்ணிட்டு இருக்கு. சொல்றேன். சான்ஸ்கிரிட்ல வா இருக்கு. செக் பண்ணிட்டு சொல்றேன். வேத ஓகே. மந்திரத்துல இல்ல. ओम शांति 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 यदक्षर पद भ्रष्टं मात्रा हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समक्षपुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर। हरिः ओम तत्सत्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। నమస్కారం. नेक्स्ट हरिओम जी, थैंक यू। हरिओम जी। ధన్యవాదాలు. ధన్యవాదాలు. हरिओम। हरि ओम जी।